श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। 31 सर्गः रामवृत्तसंश्रवः एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रवे मधुरं वाक्यं वैदेह्या व्याजहारः संश्रवे मधुरं वाक्यं वैदेह्या व्याजहारः एवं बहुविधां चिन्तां चिन्तयित्वा महाकविः संश्रवे मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन् महायशाः पुण्यशीलो महाकीर्तिः ऋजुरासीन् महायशाः राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन् महायशाः। राजर्षीणां गुणश्रेष्ठः तपसा चर्षिभिः समः राजर्षीणां गुणश्रेष्ठः तपसा चर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले चक्रवर्तिकुले जातः पुरन्दरसमो बले राजर्षीणां गुणश्रेष्ठः तपसा चर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले। अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः अहिंसारतिरक्षुद्रो गृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य
लक्ष्मीवान् लक्ष्मीवर्धनः पार्थिवव्यञ्जनैर्युक्तः पार्थिवव्यञ्जनैर्युक्तः पृथुश्री पार्थिवर्षभः ऋतुश्री पार्थिवर्षभः पार्थिवव्यञ्जनैर्युक्तः पार्थिवव्यञ्जनैर्युक्तः पृथुश्री पार्थिवर्षभः ऋतुश्री पार्थिवर्षभः पृथिव्यां चतुरान्तायां पृथिव्यां चतुरान्तायां विश्रुतः सुखदः सुखी विश्रुतः सुखदः सुखी पृथिव्यां चतुरान्तायां पृथिव्यां चतुरान्तायां विश्रुतः सुखदः सुखी विश्रुतः सुखदः सुखी पार्थिवव्यञ्जनैर्युक्तः ऋतुश्री पार्थिवर्षभः पृथिव्यां चतुरान्तायां विश्रुतः सुखदः सुखी तस्य पुत्रः प्रियो ज्येष्ठः तस्य पुत्रप्रियो ज्येष्ठः ताराधिपनिभाननः ताराधिपनिपाननः तस्य पुत्रः प्रियो ज्येष्ठः तस्य पुत्रप्रियो ज्येष्ठः ताराधिपनिभाननः ताराधिपनिपाननः रामो नाम विशेषज्ञः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम् श्रेष्ठः सर्वधनुष्मताम् रामो नाम विशेषज्ञः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम् श्रेष्ठः सर्वधनुष्मताम् तस्य पुत्रप्रियो ज्येष्ठः ताराधिपनिपाननः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम् रक्षिता स्वस्य वृत्तस्य रक्षिता स्वस्य वृत्तस्य स्वजनस्यापि रक्षिता स्वजनस्यापि रक्षिता रक्षिता स्वस्य वृत्तस्य रक्षिता स्वस्य वृत्तस्य स्वजनस्यापि रक्षिता स्वजनस्यापि रक्षिता रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य च परन्तपः धर्मस्य च परन्तपः रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य च परन्तपः धर्मस्य च परन्तपः रक्षिता स्वस्य वृत्तस्य स्वजनस्यापि रक्षिता रक्षिता जीवलोकस्य धर्मस्य च परन्तपः तस्य सत्याभिसन्धस्य तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः वृद्धस्य वचनात् पितुः तस्य सत्याभिसन्धस्य तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा सभार्यः सह च भ्रात्रा वीरप्रव्राजितो वनम् वीरप्रव्राजितो वनम् सभार्यः सह च भ्रात्रा सभार्यः सह च भ्रात्रा वीरप्रव्राजितो वनम् वीरप्रव्राजितो वनम् तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरप्रव्राजितो वनम् तेन तत्र महारण्ये तेन तत्र महारण्ये मृगयां परिधावता मृगयां परिधावता तेन तत्र महारण्ये तेन तत्र महारण्ये मृगयां परिधावता मृगयां परिधावता राक्षसा निहता शूरा राक्षसा निहता शूरा बहवः कामरूपिणः बहवः कामरूपिणः राक्षसा निहता शूरा राक्षसा निहता शूरा बहवः कामरूपिणः बहवः कामरूपिणः तेन तत्र महारण्ये मृगयां परिधावता राक्षसा निहता शूरा
बहवः कामरूपिणः जनस्थानवधं श्रुत्वा जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ हतौ च करदूषणौ जनस्थानवधं श्रुत्वा जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ हतौ च करदूषणौ ततस्त्वमर्षापहृता ततः स्वमर्षापहृता जानकी रावणेन तु जानकी रावणेन तु ततस्त्वमर्षापहृता ततः स्वमर्षापहृता जानकी रावणेन तु जानकी रावणेन तु जनस्थानवधं श्रुत्वा हतौ च करदूषणौ ततः स्वमर्षापहृता जानकी रावणेन तु वञ्चयित्वा वने रामं वञ्चयित्वा वने रामं मृगरूपेण मायया मृगरूपेण मायया वञ्चयित्वा वने रामं वञ्चयित्वा वने रामं मृगरूपेण मायया मृगरूपेण मायया समार्गमाणस्तां देवीं समार्गमाणस्तां देवीं रामः सीतामनिन्दिताम् रामः सीतामनिन्दिताम् समार्गमाणस्तां देवीं समार्गमाणस्तां देवीं रामः सीतामनिन्दिताम् रामः सीतामनिन्दिताम् वञ्चयित्वा वने रामं मृगरूपेण मायया समागमाणस्तां देवीं रामसीतामनिन्दिताम् आससादवने मित्रम् आससादवने मित्रम् सुग्रीवं नाम वानरम् सुग्रीवं नाम वानरम् आससादवने मित्रम् आससादवने मित्रम् सुग्रीवं नाम वानरम् सुग्रीवं नाम वानरम् ततः सवालिनं हत्वा ततः सवालिनं हत्वा रामः परपुरञ्जयः रामः परपुरञ्जयः ततः सवालिनं हत्वा ततः सवालिनं हत्वा रामः परपुरञ्जयः रामः परपुरञ्जयः आससादवने मित्रम् सुग्रीवं नाम वानरम् ततः सवालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत् कपिराज्यं तत् प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः सुग्रीवाय महाबलः प्रायच्छत् कपिराज्यं तत् प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः सुग्रीवाय महाबलः सुग्रीवेणापि सन्दिष्टा सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः हरयः कामरूपिणः सुग्रीवेणापि सन्दिष्टा सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः हरयः कामरूपिणः प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः विचिन्वन्ति सहस्रशः दिक्षु सर्वासु तां देवीं दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः विचिन्वन्ति सहस्रशः अहं सम्पाति वचनात् अहं सम्पाति वचनात् शतयोजनमायतम् शतयोजनमायतम् अहं सम्पाति वचनात् अहं सम्पाति वचनात् शतयोजनमायतम् शतयोजनमायतम् दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः अहं सम्पाति वचनात् शतयोजनमायतम् अस्या हेतोर्विशालाक्ष्याः अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः सागरं वेगवान् प्लुतः अस्या हेतोर्विशालाक्ष्याः अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा रूपां यथा वर्णां
वर्णाम् यथा लक्ष्मीं च निश्चिताम् यथा लक्ष्मीं च निश्चिताम् यथा रूपां यथा वर्णाम् यथा रूपाम् यथा वर्णाम् यथा लक्ष्मीं च निश्चिताम् यथा लक्ष्मीं च निश्चिताम् अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अश्रौषं राघवस्याहम् अश्रौषं राघवस्याहम् सेयमासादिता मया सेयमासादिता मया अश्रौषं राघवस्याहम् अश्रौषं राघवस्याहम् सेयमासादिता मया सेयमासादिता मया विररामैव मुक्त्वासौ विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः वाचं वानरपुङ्गवः विररामैव मुक्त्वासौ विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः वाचं वानरपुङ्गवः अश्रौषं राघवस्याहम् सेयमासादिता मया विररामैव मुक्तासौ वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता विस्मयं परमं गता जानकी चापि तच्छ्रुत्वा जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता विस्मयं परमं गता ततः सा वक्रकेशान्ता ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् सुकेशी केशसंवृतम् ततः सा वक्रकेशान्ता ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् सुकेशी केशसंवृतम् उन्नम्य वदनं भीरुः उन्नम्य वदनं भीरुः शिंशपामन्ववैक्षत शिंशपामन्ववैक्षत उन्नम्य वदनं भीरुः उन्नम्य वदनं भीरुः शिंशपामन्ववैक्षत शिंशपामन्ववैक्षत जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् उन्नम्य वदनं भीरुः शिंशपामन्ववैक्षत निशम्य सीता वचनं कपेश्च निशम्य सीता वचनं कपेश्च निशम्य सीता वचनं कपेश्च निशम्य सीता वचनं कपेश्च दिशश्च सर्वा प्रदिशश्च वीक्ष्य दिशश्च सर्वा प्रदिशश्च वीक्ष्य दिशश्च सर्वा प्रतिशश्च वीक्ष्य दिशश्च सर्वा प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम स्वयं प्रहर्षं परमं जगाम स्वयं प्रहर्षं परमं जगाम स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति सर्वात्मना राममनुस्मरन्ति सर्वात्मना राममनुस्मरन्ति सर्वात्मना राममनुस्मरन्ति निशम्य सीता वचनं कपेश्च दिशश्च सर्वा प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति सातिर्यगूर्ध्वं च तथाप्यधस्तान् सातिर्यगूर्ध्वं च तथाप्यधस्तात् सातिर्यगूर्ध्वं च तथाप्यधस्तात् सातिर्यगूर्ध्वं च तथाप्यधस्तात् निरीक्ष्यमाणा तमचिन्त्य बुद्धिं निरीक्ष्यमाणा तमचिन्त्य बुद्धिम् निरीक्ष्यमाणा तमचिन्त्य बुद्धिं निरीक्ष्यमाणा तमचिन्त्य बुद्धिम् ददर्श पिङ्गाधिपतेरमात्यम् ददर्श पिङ्गाधिपतेरमात्यम् ददर्श पिङ्गाधिपतेरमात्यम् ददर्श पिङ्गाधिपतेरमात्यम् वातात्मजं सूर्यमिवोदयस्थम् वातात्मजं सूर्यमिवोदयस्तम् वातात्मजं सूर्यमिवोदयस्थम् वातात्मजं सूर्यमिवोदयस्तम् साधीर्यगूर्ध्वं च तथाप्यधस्तान् निरीक्ष्यमाणा तमचिन्त्य
बुद्धिम् ददर्श पिङ्गाधिपतेरमाद्यम् वातात्मजम् सूर्यमिवोदयस्तम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रामवृत्तसंश्रवो नाम एकत्रिंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम